ॐ कल्याण्यै नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ मायायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ सुन्दर्यै नमः ॐ सौभाग्यवत्यै नमः ॐ क्लीङ्कार्यै नमः ॐ सर्वमङ्गलायै नमः ॐ ह्रीङ्कार्यै नमः ॐ स्कन्दजनन्यै नमः ॐ परायै नमः ॐ पञ्चदशाक्षर्यै नमः ॐ त्रैलोक्यै नमः ॐ मोहनाधीय नमः ॐ सर्वेस्यै नमः ॐ सर्वरूपिण्यै नमः ॐ सर्वसंक्षोभिन्यै नमः ॐ पूर्णाय नमः ॐ नवमुद्रेश्वर्यै नमः ॐ शिवायै नमः ॐ अनङ्गकुसुमाख्याय नमः ॐ अनङ्गभुवनेश्वर्यै नमः ॐ निचायै नमः ॐ निश्चक्लिन्नाय नमः ॐ मोहिन्यै नमः ॐ परमायै नमः ॐ आनन्ददाय नमः ॐ कामेश्यै नमः ॐ तरुणाय नमः ॐ कलायै नमः ॐ कलावत्यै नमः ॐ भगवत्यै नमः ॐ पद्मरागकिरीटिन्यै नमः ॐ सौगन्धिन्यै नमः ॐ सरिद्वेण्यै नमः ॐ मन्त्रिण्यै नमः ॐ मन्त्ररूपिण्यै नमः ॐ तत्त्वत्र्यय नमः ॐ तत्त्वमयै नमः ॐ सिद्धायै नमः ॐपुरवासिन्यै नमः ॐ श्रियै नमः ॐ मध्यै नमः ॐ महादेव्यै नमः ॐ कौळिन्यै नमः ॐ परदेवतायै नमः ॐ कैवल्यरेखायै नमः ॐ वसिन्यै नमः ॐ सर्वेश्वर्यै नमः ॐ सर्वमातृकायै नमः ॐ विष्णुस्वरूपिण्यै नमः ॐ देवमात्रे नमः ॐ सर्वसम्पत्प्रदायिन्यै नमः ॐ किङ्कर्यै नमः ॐ मात्रे नमः ॐ गीर्वाण्यै नमः ॐ सुरापानामोदिन्यै नमः ॐ माधाराय नमः ॐ हितपत्निकायै नमः ॐ स्वाधिष्ठानसमाश्रयायै नमः ॐ अग्नाय नमः ॐ पद्मासनासीनायै नमः ॐ विशुद्धास्थलसंस्थितायै नमः ॐ अष्टत्रिसंसत्कलामूर्त्यै नमः ॐ सुषुम्नायै नमः ॐ चारुमध्यमायै नमः ॐ योगीश्वर्यै नमः ॐ मुनिध्येयायै नमः ॐ परब्रह्मस्वरूपिण्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्रचौडायै नमः ॐ पुराणागमरूपिण्यै नमः ॐकारादय नमः ॐ महाविद्याय नमः ॐ महाप्रणविन्यै नमः ॐ पञ्चप्रणवरूपिण्यै नमः ॐ भूतेश्वर्यै नमः ॐ भूतमयै नमः ॐ पञ्चासद्वर्णरूपिण्यै नमः ॐ षोडसंन्यासमहाभूषायै नमः ॐ कामाक्ष्म्यै नमः ॐ दलमातृकायै नमः ॐ आधारशक्त्यै नमः ॐ लक्ष्म्यै नमः ॐ त्रिपुरभैरव्यै नमः ॐ शाम्भव्यै नमः ॐ सच्चिदानन्दरूपिण्यै नमः ॐ माङ्गल्यदायिन्यै नमः ॐ मान्यायै नमः ॐ सर्वमङ्गलदायिन्यै नमः ॐ योगलक्ष्म्यै नमः ॐ भोगलक्ष्मी नमः ॐ राज्यलक्ष्मी नमः ॐ त्रिकोणगायै नमः ॐ सर्वसौभाग्यसम्पन्नाय नमः ॐ सर्वसम्पत्तिदायिन्यै नमः ॐ नवकोणपुरावासाय नमः ॐ बिन्दुत्रयसमन्वितायै नमः